यं रक्षन्ते इति नवर्चस्य सूक्तस्य कण्वो घौरः ऋषिः वरुणमित्रार्यमणः चतुर्थात् षष्ठान्ताः आदित्याः देवताः गायत्रे छन्दः ॐ यं रक्षन्ति प्रचेतसो वरुणो मित्रो अर्यमा नोचित् सदभ्यते जनाः यं बाहुते एव पिप्रतिपान्तिमर्त्यं वृषः अरिष्टः सर्व एधते विदुर्गा विद्विषः पुरोघ्नन्ति राजा न एषां नयन्ति दुरितातिरः सुगः पन्था अनृक्षर आदित्या सऋतं यते नात्रा आवखादो अस्ति वः यं यज्ञन्न यथा नर आदित्या रुजना आपथा प्रवस्सधीतये न शत सरत्नं मर्त्यो वसु विश्वन्तोकमुतत्मना अच्छा आगच्छत्यस्तृतः कथारा आधाम सखायस्तोमं मित्रस्या आर्यम्णः महिप्सरो वरुणस्य मा वोघ्नन्तं मा शपन्तं प्रतिवोचे देवयन्तं सुम्नैरिद्व आविवासे चतुरश्चिद्ददमानाद्भिवेयादानिधातोः न दुरुक्ताय स्पृहयेत् सम्पूषन्नध्वनस्तिर इति दशर्चस्य सूक्तस्य कण्वो घौरः ऋषिः पूषा देवता गायत्री छन्दः ॐ सम्पूषन्नध्वनस्तिरव्यं हो विमुचो न पात सक्ष्वा देवप्रणस्पुरः यो नः पूषन्नघो वृको दुष्येव आदिदेशते अपस्मतं पथो जहे अपत्यं परिपन्थिनं मुषेवाणं हुरश्चितं दूरमधिश्रुतेरजा त्वन्तस्य द्वया विनोघशं सस्य कस्यचित् पदाभितिष्ठत पुषिम् आतत्ते एदस्रमन्तुमः पूषन्नवो वृणीमहे येन पितॄन चोदयः अधा नो विश्वसौभगहिरण्यवाशे मत्तमा धना आनि सुषणा आकृधे अतिनः सश्चतो नय सुगानः सुपथा आकृणु पूषन् निह क्रतुं विदः अभिसूय वसन्नयननवज्वारो अध्वने पूषन् निह क्रतुं विदः शग्धिपूर्धिप्रयं च शिशेः प्रास्युदरं पूषन् निह क्रतुं विदः न पूषणं मेथामसि सूक्तैरभिगृणीमसे वसो निदस्ममीमहे कद्रुद्राय इति नवर्चस्य सूक्तस्य कण्वो घौरः ऋषिः रुद्रः तृतीयः रुद्रः मित्रावरुणौ च सप्तमात् नवमान्ताः सोमः देवताः गायत्री नवमः अनुष्टुप् छन्दः ॐ कद्रुद्राय प्रचेतसे मीळ्हुष्टमाय तव्यसे ओचे मशन्तमं हृदे यथा नो अदितिः करत्पश्वेन्द्रुभ्यो यथा गवे यथा तोकाय रुद्रियं यथा नो मित्रो वरुणो यथा रुद्रश्चिके एतते यथा विश्वे सजोषसः गाथपतिं मेधपतिं रुद्रञ्जला आशभेषजं तच्छंयोः सुम्नमीमहे यः शुक्र इव सूर्यो हिरण्यमिव रोचते श्रेष्ठो देवानां वसुः शन्नः करत्यर्वते सुगम्मेषाय मेष्ये नृभ्यो नारिभ्यो गवे अस्मे सो ओमश्रियमधिनिधे हि शतस्य नृणां महिष्यवस्तु विनृम्णं मानः सोमपरिबाधो मारातयो जुहुरन्ता आन इन्दो वाजे भजा यास्ते प्रजा अमृतस्य परस्मिन् धामन्नृतस्य
मूर्धानाभा सोमवेन आभूषन्ते सोमवेदः